नमो नमः सर्वेभ्यो मित्रेभ्यो नमः सर्वाभ्यश्च नमः। अधुना अहं किञ्चित् विवक्षुरस्मि। विषयः अस्ति कथं वयं सर्वे जागरूकाः भवेम। जागरूकस्य कृते बहु नियमाः समायान्ति। यदा वयं जागरूकाः भविष्यामः इति कथनं कथ्यते तदा विषयः भवति कदा जागरूकाः भवेम। सर्वदा किं, शयनकाले किं, शयनकाले मनुष्यः जागरूकः भवितुं नार्हति। तदा सः सुप्तः, यः सुप्तः स गुप्त इव भवति। सुप्तसमये अपि विपदसमायाति, यथा प्रान्तीयक्षेत्रे भवति, शत्रूणाम् आक्रमणं भवति। यः सुप्तः स सुप्तः भवति, सुप्तः लुप्तः भवति। अतः जागरूकाः भवेम। कथं जागरूकाः भवेम, कदा जागरूकाः भवेम? जागरूकाः कदा भवेम यदा प्रश्नः भवति, सर्वस्मिन् काले जागरूकाः भवेम। पठनं समये भवतु, पाठनं भवतु, भोजनं भवतु, क्रीडनं भवतु, क्रयं विक्रयं भवतु, सर्वदा जागरूकाः भवेम। ये जागरूकाः भवन्ति ते विद्वांसः भवन्ति। अतः जागरूकाः सर्वे भाव्यं, जागरूकाः जनाः अस्मिन् संसारे प्रशस्यन्ते। जागरूकाणाम् एव आदरः भवति, समादरः भवति। अतः वयं यत्र कुत्र भवेम तत्र तत्र जागरूका भवेम। जागरूका ये भवन्ति, ये जागरूकाः भवन्ति, तेषां कः लाभः भवति? अयम् एव लाभः भवति यत् ये जागरूकाः भवन्ति तेषां कार्यं सम्यक्तया भवति। ये अनवधानतया कार्यं कुर्वन्ति ते कार्ये सफलतां न प्राप्नुवन्ति। अतः जागरूका भाव्यम्। ये जागरूकाः भवन्ति तस्य कृते तेषां तासां वा अर्थः अनिर्न भवति, अर्थः प्राप्यते। यथा अर्थः समायाति तादृशः अर्थः अस्माकं कार्ये एव नियोजितः भवति। जागरूकः अर्थस्य सद्व्यवहारं कर्तुं समर्थाः भवन्ति। यदि दानं दातुम् इच्छन्ति तदा विचारेण ते दानं यच्छन्ति। किमपि आत्मनः कृते, परिवारस्य कृते अपि स्थापयन्ति। अतः जागरूकाः भवेम इति प्रश्नस्य उत्तरेण अनेकानि उत्तराणि समागच्छन्ति। व्यापारी जागरूकः भवेत्, विद्यार्थी जागरूकः भवेत्, शिक्षकः जागरूकः भवेत्, चिकित्सकः जागरूकः भवेत्, व्यापारी जागरूकः भवेत्, आरक्षकः अधिकतया जागरूकः भवेत्, प्रशासनं जागरूकः भवेत्, सर्वे जागरूकाः भवेयुः। ये जागरूकाः भवन्ति ते कार्येषु सफलाः भवन्ति। अतः जागरूकाणाम् आदरः भवति, वयं सर्वे जागरूकाः भवेम।
सर्वेषु कार्येषु यदि वयं जागरूकाः भवेम तर्हि अस्माकं कार्ये हानिर्न भवति, वयं साफल्यं प्राप्नुमः। अतः साफल्यं प्राप्तुं, सफलतां प्राप्तुं, योग्यतां प्राप्तुं, योग्यतां प्रदर्शयितुं, योग्यं विवेचयितुं वयं जागरूकाः भवेम। ये जागरूकाः भवन्ति ते राष्ट्रस्य कृते सम्पत्स्वरूपाः भवन्ति। जागरूकाः सर्वदा साफल्यं प्राप्नुवन्ति एव। जागरूकाणां विपदः नश्यन्ति। जागरूकाः बहु समीचीनतया कार्याणि समाप्य आत्मनः कृते स्थिरताम् एव अनुभवन्ति। करणीयस्य विषये ध्रुवत्वम् अपि आहरन्ति। करणीयस्य कार्यस्य विषये समुचितम् असमीचितम् असमुचितं समीचीनं समीचीनम् असमीचीनं जागरूकाः एव बोद्धुं शक्नुवन्ति। अतः वयं जागरूकाः भूत्वा आत्मानं सर्वोतदिशा स्थिरीकृत्य आत्मानं सुरक्षां प्रदाय सर्वविधं कार्यं कृत्वा समाजे आदर्शरूपः अहं आदर्शरूपः भवेयं, वयं आदर्शरूपाः भवेम। सम्पूर्णतया वयम् आदर्शरूपाः भवेम। अनेन व्यक्तेः समाजस्य राष्ट्रस्य कल्याणं भवति। अतः ये मान्याः वरिष्ठाः गरिष्ठाः विद्वांसः बहुशिक्षिताः अर्धशिक्षिताः स्वल्पशिक्षिताः ये अपि भवन्ति अस्मिन् संसारे सर्वैः जागरूकता अनुवर्तितव्या। नमो नमः।